वाणिज्योद्योग मंत्री पीयूष गोयलः विश्वासं प्रकटितवान् यत् देशस्य वस्तुजात तत्सम्बद्धसेवा निर्यातादिषु अस्मिन् वर्षे $750 अपि पारगमनं संभावयितुं शक्यं। तावत् विगतवर्षस्य निर्याताकलनमपि एतस्मिन् वर्षे फेब्रुवरी मासे एव लब्धम्। देशे जायमानानां G20 इति सदस्यदेशैः सम्बद्धानां विविध गोष्ठीनां क्रमे वित्तीय समावेशनाय वैश्विक सहभागिताम् उद्दिश्य द्विदिवसीय गोष्ठ्याः आयोजनं श्वः प्रभृति हैदराबादे। गोष्ठीम् अतिरिच्य वैश्विक दक्षिणवर्ति विकास्यमान देशानां मध्ये ज्ञानानुभवादीनाम् आदानप्रदानादिकम् आलक्ष्य समूहसत्रस्य आयोजनं जातम्। ईरान देशेन घोषितस्थानत्रये अवाप्तानां यूरेनियम तत्त्वस्य कणानां दीर्घकालतः लम्बमानम् अन्वेषणम् अभिलक्ष्य अन्ताराष्ट्रिय परमाणूर्जाभिकरणाय सहयोगार्थं स्वीकृतिः प्रकटिता। ईरान देशस्य अभिकरणम् अधिकसूचनाः प्रदातुं तत्तत् स्थानं यावत् प्राप्तुमपि स्वपक्षतः साहाय्यं करिष्यति। विमेन्स प्रीमियर लीग इत्यस्याः क्रिकेट प्रतियोगितायाः प्रथमस्पर्धायां मुम्बै इंडियन्स इत्येतस्य दलस्य प्रकृष्टः विजयः। गुजरात जायंट्स इत्येतत् दलं तावत् मुम्बै इंडियन्स इत्येतेन दलेन 43 धावनाङ्कैः पराभूतम्। अथ दुबई टेनिस चैंपियनशिप इत्यस्यां टेनिस प्रतियोगितायां रूसदेशीयः नियेल मेदवेदेव इत्येषः स्वदेशस्य एव क्रीडकम् एंड्री रुबलेव इत्येतं 6-2 इत्यङ्कान्तरालेन पराभूय प्रतियोगितां स्वायत्तीकृतवान्। तावत् मेदवेदेव द्वारा अजस्रं तृतीयवारं ATP इत्याख्यः विशेषजयः समर्जितः। अभिवादे अहमस्मि नारायण दत्त मिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। वाणिज्योद्योगमन्त्री पीयूष गोयलः विश्वासं प्रकटितवान् यत् देशस्य वस्तुजात तत्सम्बद्धसेवा निर्यातादिषु एतस्मिन् वर्षे $750 मितराशिः अपि पारगमनं संभावयितुं शक्यम् इति। तावत् विगतवर्षस्य निर्याताकलनमपि एतस्मिन्नेव वर्षे फेब्रुवरी मासे लब्धम्। नवदिल्ल्यां रायसीना संवादिक कार्यक्रमे पीयूष गोयलः गुणवत्तायां जागरूकतायाः कृते सर्वकारस्य प्रयासान् प्रकाशितवान्। असौ प्रत्यपादयत् यत् गुणवत्ता नियन्त्रणादेशानां संख्यायां 4 गुणाधिका वृद्धिः जाता अस्ति इति। देशे जायमानानां G20 इति सदस्यदेशैः सम्बद्धानां विविधगोष्ठीनां क्रमे वित्तीय समावेशनाय वैश्विक सहभागिताम् उद्दिश्य द्विदिवसीय गोष्ठ्याः आयोजनं श्वः प्रभृति हैदराबाद नगरे स्यात्। गोष्ठीम् अतिरिच्य वैश्विक दक्षिणवर्ति विकास्यमान देशानां मध्ये ज्ञानानुभवादीनाम् आदानप्रदानादिकम् आलक्ष्य समूहसत्रस्य आयोजनं जातम्। अस्मादुपवेशनात् प्राक् शनिवासरे भारतस्य वैश्विक दक्षिणस्य च संयुक्त भविष्यम् एका दृष्टिः इत्यस्मिन् विषये चिन्तनं जातम्। G20 इत्यस्य भारतस्य मुख्य समन्वयकेन हर्षवर्धन श्रृंगला इत्येतेन प्रोक्तं यत् भारतं सर्वैः देशैः साकं समुचित नीतीनाम् अनुभव विनिमये तत्परम् अस्ति। हरियाणा राज्यस्य गुरुग्रामे G20 भ्रष्टाचाररोधक कार्यसमूहस्य उपवेशनार्थम् एकत्रितैः प्रतिनिधिभिः राज्यस्य कला संस्कृतेः आनन्दः अपि आस्वादितः। केन्द्रीयान्वेषणाभिकरणेन नैजानुशिक्षणकेन्द्रैः अभियान्त्रिक्यादिविषयान् आश्रित्य 21-2000 वर्षे आयोजितायां संयुक्तप्रवेशपरीक्षायां भ्रष्टाचारसम्बद्धप्रकरणं यदा प्रभृति प्राकाश्यमागतं ततः सातत्येन जायमाने अन्वेषणक्रमे एकः आरोपी निगडीकृतः अस्ति। आरोपी एषः आरक्षिभ्यः पलायमानः प्रोच्यते। तावत् गुरुग्रामे तदीयनिगडनात् पश्चात् ह्यः न्यायालयपरिसरतः एव 5 दिवसानाम् आरक्षिनिगडने सह प्रेषितं गतः अस्ति। वस्तुतः संयुक्तप्रवेशपरीक्षायाः पूर्वमेव प्रश्नपत्रस्य पूर्वत्र प्रकटीभवनं पूर्वमेव दत्तधनेभ्यः उत्तरसहित प्रश्नपत्रस्य प्रेषणादिपरं भ्रष्टाचारप्रकरणं तेन जनेन सह सम्बद्धम् इति प्रोच्यते।
प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् प्रधानमंत्री गतिशक्ति राष्ट्रिय योजनया भारतस्य आधारिक संरचनासु अथ मल्टी मॉडल लॉजिस्टिक इत्यत्र च आमूलचूलं परिवर्तनं भविष्यति। असौ न्यगदत् यत् भारतेन आधारिक संरचनानां विकासेन साकं 47-उत्तर-2000 यावत् विकसित राष्ट्राणां पंक्तौ स्वीय समावेशनस्य लक्ष्यम् अधिगम्यते। प्रधानमन्त्रिणा प्रोक्तं यत् आधारिक संरचनाः अर्थव्यवस्थायाः केन्द्रीया धुरा भवति। प्रधानमंत्री इंफ्रास्ट्रक्चर एंड इन्वेस्टमेंट इम्प्रूविंग लॉजिस्टिक एफिशिएंसी विथ पीएम गतिशक्ति नेशनल मास्टर प्लान इत्यस्मिन् विषये ह्यः वित्त संकल्पनायाः पश्चात् एकां वेबिनार संगोष्ठीं सम्बोधयति स्म। प्रधानमंत्री प्रोदितवान् यत् देशेन निज विकास गतिः परिष्करणीया ततः तीव्रगत्या च अग्रे वर्धनीयम्। असौ उदीरितवान् यत् प्रधानमंत्री गतिशक्ति योजना अर्थव्यवस्था वर्धनस्य आधारिक संरचनानां नियोजनस्य विकासस्य च व्यापकम् उपकरणम् अस्ति। गतिशक्ति नेशनल मास्टर प्लान भारत के इंफ्रास्ट्रक्चर का, भारत के मल्टी मॉडल लॉजिस्टिक्स का कायाकल्प करने जा रहा है। ये इकोनॉमी और इंफ्रास्ट्रक्चर प्लानिंग को, डेवलपमेंट को एक प्रकार से इंटीग्रेट करने का एक बहुत बड़ा टूल है। ह्यः रायसीना संवाद कार्यक्रमस्य अन्तिमं तृतीयं दिनं च आसीत्, यत्र विविध विषयेषु वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या, विदेश राज्यमन्त्रिपदासीना मीनाक्षी लेखी, उद्योगमन्त्री पीयूष गोयलः अन्ये च गणमान्याः चर्चायां भागं गृहीतवन्तः। अत्र अवसरे वित्तमन्त्रिपदासीना निर्मला सीतारामन् G20 इत्यस्य सदस्यदेशानाम् उपवेशने भारतं वैश्विकस्तरत्वेन प्रतिपादितवती। नवदिल्ल्यां रायसीना डायलॉग इति संवादकार्यक्रमे श्रीमती सीतारामन् उक्तवती यत् लघ्वीनाम् उदीयमानानां विकासशीलानां च अर्थव्यवस्थानां ऋणस्य विषयः सर्वसम्मतिपूर्वकं गंभीरतया साकम् अत्र उत्थापितं गतः। सीतारामन् वर्यया बहुपक्षीय संस्थानानां परिष्कारस्य आवश्यकता अपि साम्रेडिता। सा सबलं प्रोक्तवती यत् एषा प्रक्रिया विलम्बिता न स्यात्। तया उक्तं यत् बहुपक्षीय विकास संस्थानेभ्यः एकविंश्याः शताब्द्याः समाह्वानानां प्रत्युत्तरार्थं भारतस्य पार्श्वे एकं विशेषज्ञमण्डलमस्ति। तया देशस्य सततार्थिक विकासाय उत्तरदायीनि अन्यकारकाणि प्रत्यपि ध्यानाकर्षणं कृतम्। एतेषु कारकेषु सम्यक् प्रशिक्षिताः युवानः, सुगमापणार्थं मध्यमवर्गजनाः, प्रौद्योगिकी सञ्चालितः निवेशः, सार्वजनिकाधारभूताः संरचनाः, विधिनियमस्य शासनं च समाविशन्ति। अनया प्रोक्तं यत् देशे व्यवसाये सुगमतार्थं साम्प्रतिक लोकतान्त्रिक व्यवस्थायाः अपि बृहती भूमिका अस्ति। Yes, India, and we all know that Honorable Prime Minister has been speaking about how multilateral institutions need reform. And when we say multilateral institutions, they include World Bank and others, which are all dealing with development issues and funding of development issues. On that, India proposed to have an expert panel look at those issues which are so important for making these multilateral development institutions ready for 21st century challenges. विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण भूटानस्य विदेशमन्त्रिणा टाण्डी दोर्जी इत्यमुना साकं सम्भाषणम् आचरितम्। विदेशमन्त्री रायसीना संवाद कार्यक्रमे तस्य सक्रिय सहभागितार्थं प्रसन्नता प्रकटिता। मेघालयस्य राज्यपालेन फागू चौहानेन नवनिर्वाचित राज्य विधानसभायै वरिष्ठ निर्वाचितस्य विधायकस्य टिमोथी डी शीरा इत्यस्य कृते अस्थायी विधानसभाध्यक्षपदव्यै शपथवचनं कारितम्। एषः शपथसमारोहः शिलांग राजभवने समनुष्ठितः। अत्रान्तरे उपमुख्यमन्त्री प्रस्टोन तिनसोंग इत्येषः अपि राज्ये अनुचितकार्येषु संलग्नजनेभ्यः कठोर कार्यान्वयनस्य सञ्चेतनां प्रदत्तवान्। मेघालयस्य आरक्षिमहानिदेशकः डॉक्टर LR बिश्नोई उक्तवान् यत् पश्चिमवर्ति जयन्तिया पर्वत जनपदस्य सहासनियंग इत्याख्ये ग्रामे सञ्चाररोधादेशः प्रवर्तितः अस्ति।
राष्ट्रीय जलाभियानं जनसहभागितायाः माध्यमेन सक्रिय सामुदायिक सम्बद्धतां जलसुरक्षित भविष्यं च प्राप्तुम् इच्छति। जलस्य महत्त्वं महिलाः अतिरिच्य न कश्चन सम्यक्तया बोद्धुम् अर्हति। ग्रामीणमहिलाः जलस्य कृते अतीव कष्टानि सम्मुखीकुर्वन्ति, येन खलु ताः स्वस्य कृते समयदानाभावेन सह तासां यथोचितं जीवनमपि कठिनं जायते। एतत् सर्वं निध्याय एव अभियानमेतत् साकारीकर्तुं प्रसारभारत्या जलशक्तितः नारीशक्तिः इति विषये एकम् एनिमेटेड् वीडियो इति लघ्वानुप्राणितं दृश्याङ्कनं विरच्यते। एतस्मिन् दृश्याङ्कने राष्ट्रियजलाभियानस्य शुभङ्करस्य पीकू नाम पात्रस्य मुख्य भूमिका अस्ति। दृश्याङ्कनस्य माध्यमेन ग्रामेषु जलस्य महत्तायां तदुपलब्धतायां महिला शक्तीकरणे च बलं प्रदत्तमस्ति। सार्वजनिकप्रसारकेण दूरदर्शनेन अतीव आकर्षक दृश्याङ्कनेन साकम् एषः सन्देशः प्रसारितः अस्ति। सर्वकारस्य महत्वाकाङ्क्षी योजना प्रतिगृहं जलम् इति प्रयासं सफलीकर्तुं महिलानाम् आधिक्येन शक्तीकरणमेव एतस्य मुख्यं लक्ष्यम्। विमेन्स प्रीमियर लीग इत्यस्याः क्रिकेट प्रतियोगितायाः प्रथमस्पर्धायां मुम्बै इंडियन्स इत्येतस्य दलस्य प्रकृष्टः विजयः जातः। गुजरात जॉयंट्स इत्येतत् दलं तावत् मुम्बै इंडियन्स इत्येतेन दलेन 43 धावनाङ्कैः पराभूतम्। दुबई टेनिस चैंपियनशिप इत्यस्यां टेनिस प्रतियोगितायां रूसदेशीयः नियेल मेदवेदेव इत्येषः स्वदेशस्यैव क्रीडकम् एंड्री रुबलेव इत्येतं 6-2 इत्यङ्कान्तरालेन पराभूय प्रतियोगितां स्वायत्तीकृतवान्। तावत् मेदवेदेव द्वारा अजस्रं तृतीयवारं ATP इत्याख्यः विशेषजयः अधिगतः अस्ति। प्रियदर्शकाः, एतस्याः वार्ताप्रस्तुतेः पश्चादेव अस्मदीय साप्ताहिक वार्तावली कार्यक्रमस्य पुनः प्रसारणं भवद्भिः द्रष्टुं शक्यम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।